हनुमान् श्रीपदो वायुपुत्रो रुद्रो नघोजरः अमृत्यवीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशकः शिवः शर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वगम्यः सुखो यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवः स्वर्मर्हलोको जनो लोकस्तपो व्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवो धर्मप्रतिष्ठाता रामेष्ठफल्गुणप्रियः गोष्पदीकृतवाराशि पूर्णकामोधरापतिः रक्षोघ्नपुण्डरीकाक्ष शरणागतवत्सलः जानकी प्राणदाता च रक्षप्राणापहारकः पूर्णसत्त्वपीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः बुभुक्कारः तारातिर्गर्वपर्वतवेदनः हेतुर्मान् प्रांशुबीजं च विश्वभर्ता जगद्गुरुः जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्मयभञ्जनः पार्थध्वजो वायुपुत्रो अमितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्म पुच्छो रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिपदश्चैव समुद्रः श्रीपदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्व जेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिग्रह ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशोजितरोधश्च रामभक्तिविधायकः ध्याता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरो पिप्पलाश्रयसिद्धिदः सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च
कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्य राशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मण प्राणदाता च सीता जीवन हेतुकः रामध्येयो ऋषिकेशो विष्णुभक्तो जटिबली देवारिदर्पहा होता कर्ता हर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमान्शद्दुराराध्यः तपस्साध्यो मरेश्वरः जानकी घनशोकोत्थ तापहर्ता परात्परः वाङ्मयः सदसद्रुपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्का विदाहकः पुच्छबद्धो यातु धानो यातु धान रिपुप्रियः छायापहारि भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पि विश्वेश पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निवृत्तिरेव च वरुणो वायुगतिमान् वायुः कौबेर्ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यो शनैश्चरः राहुकेतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृतदेवारिः दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविः हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रडिनोडीन गतिमान् सद्गतिस्पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाप्मानिष्कलङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवीयप वह्निर्दिक्काल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योद्गीतश्च वेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रमालिभूतात्मा सुरभिकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिर्नुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शार्वरीपतिः किलिकिल्यारवत्रस्त भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतः पुमान् अपस्मारहरः स्मर्ते श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारं कपीश्वरः नादरूपः परब्रह्म ब्रह्म ब्रह्मा पुरातनः एको नैको जनः शुक्ल स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशा बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्यासो बृहन्नेत्रो बृहद्गलः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः
सप्तपातालगामी च मलयाचल संश्रयः उत्तराशास्थितः श्रीदो दिव्यौषधवशः खगः शाखामृगः कपीन्द्रश्च पुराणः श्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जिताराशिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसार भयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो युक्ताकारो जयप्रदः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षश्च मायानिर्मितविश्वपः मायाश्रयश्च निर्लेपो मायानिर्वञ्चकसुखः सुखी सुखप्रदो नागो महेश कृतसंस्थवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञसम्मानः तपश्चक्षुश्च भैरवः घ्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानदः नेति नेतिति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासः कविरङ्गिराः भृगुर्वसिष्ठश्च वनः तुम्बुरुर्नारदो मलः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयुतस्वरः राजेन्द्रो भूपति कण्ठ माली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपकीशपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् कामजित् कामदहन कामकाम्य फलप्रदः मुद्रहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णु भक्तो भयवरप्रदः दर्पः दर्पदो दृप्तः शतमूर्तिः अमूर्तिमान् महानिधिर्महाभोगो महाभोगो महार्थदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनः सिंहो नित्यो धर्मप्रमोदनः जितामित्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरि दक्षिणः सिद्धार्थसिद्धिदः सिद्ध सङ्कल्पसिद्धिहेतुकः सप्तपातालभरणः सप्तर्षिगणवन्दितः सप्ताभिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमात्र निषेवितः सप्तलोकैकमुकुटः सप्तहोतास्वराश्रयः सप्तच्छन्दोनिधि सप्त छन्द सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधाविकीर्तिदः शोक हरिदौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्नपुत्रपौत्रदः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखघ्नुबन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखली कवची खड्गी
भ्राजिष्णुर्विष्णुसारथिः बहुयोजनविस्तीर्ण पुच्छपुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचग्रहघातुकः बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रशतक्रतुः शतमन्युस्तुतस्तुत्य महातेजो महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोघ्नहस्तो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामो परात्मकः समीरतनयो बोधा तत्त्वविद्याविशारदः अमोघो मोघवृद्धिश्च इष्टदो निष्टनाशकः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्तिधन्यसुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशि सुरेश्वरः अचलोद्धारको नित्य सेतुकृद्रामसारथिः आनन्द परमानन्दो मत्स्यकूर्मो निधिशमः वराहो नारसिंहश्च वामनो जमदग्निजः रामकृष्णः शिवो बुद्ध कल्की रामाश्रयो हरः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षसुराध्यक्षो विश्रमो जगतां पतिः जगन्नाथ कपिश्रेष्ठ सर्वावास सदाश्रयः सुग्रीवादिस्तुतः शान्तः सर्वकर्मप्लवङ्गमः नखदारितरक्षश्च नखायुधविशारदः कुशलः सुधरः शेषो वासुकिस्तक्षकस्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीपकैवल्यो गरुडपन्नगो गुरुः किल्यारावहताराति गर्वपर्वतभेदनः वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो यचञ्चलः सुस्वस्थोष्टास्य हा दुःख शमनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहनो बलः मेघनादरिपुर्मेघ नादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेश सताङ्गतिः श्रीकण्ठ श्रीकण्ठश्च सहाय सहनायकः अस्थूलस्त्वननुर्भर्गो देव संसृतिनाशनः अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधिः अकल्मषः सत्यहेतु सत्यगः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यसत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः सुधिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत् मैनाकवन्दितः सूक्ष्म दर्शनो विजयो जयः क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठप्रसन्नात्मा हृस्वनासो वृकोदरः लम्बोष्ठकुण्डलिचित्र मालियोगविदाम्बरः विपश्चित्कविरानन्द विग्रहोऽनन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मा योगतत्परः योगवेद्यो योगकर्ता योगयोनिर्दिगम्बरः अकारादिक्षकारान्त वर्गनिर्मितविग्रहः उलूखलमुखः सिंह संस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानु श्लिष्टपाणि शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्
ग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृद्वृक्ष कम्पनो भूमिकम्पनः गुणप्रवाह सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्या भयध्वंसी रुक्मवर्णः कपालभृत अनाकुलो भवोपायो न पायो वेदपारगः अक्षरः पुरुषो लोक नाथो रक्ष प्रभुर्दृढः अष्टाङ्गयोगफलभुक सत्यसन्धः पुरुष्टतः श्मशानस्थाननिलय प्रेतविद्रावणक्षमः पञ्चाक्षरः परः पञ्च मातृको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचार शूरसेनविदारकः वृद्धप्रमोदश्चानन्द सप्तजिह्वापतिर्धरः नवद्वारपुराधार प्रत्यग्रसामगायकः षट्चक्रधाम स्वर्लोको भयहृन्मानदो मदः सर्ववश्यकरः शक्तिर्नेता चानन्तमङ्गलः अष्टमूर्तिर्धरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतु सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः लोहाङ्ग सर्वविद्धन्वि षट्कलः शर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञ स्तारक ब्रह्म तत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निर्गलः शूली मालिगर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमाला विभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्ष रक्षो भूतौघभञ्जनः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजा सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञ पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रिय ईडितः स्मृतिर्बीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवार श्रीभूदुर्गा च कामदृक् सदा गतिर्मातरिष्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धु रन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकपरानन्द परेश प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीराम पादसेवाधुरन्धरः इति श्री आञ्जनेय सहस्रनाम स्तोत्रम् सम्पूर्णम्।